नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु नित्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु प्रत्ययरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रामिरण्यमयीं लक्ष्मीं जातवेदो महावः तामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्याग्निन्देया कामेश्वरं पुरुषानः अश्वपूर्वां रथमध्याम् हस्तिनाथप्रबोधिनीं श्रियं पार्वे श्रीमार्गेवी जोषता कांसस्मितां हिरण्यप्राकारां महारां ज्वलन्ते दत्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहो पर्वे श्रियं चन्द्राप्रभासां यशसा ज्वलन्ते श्रियं लोके दैवजुष्टामुदारां तां पद्मनीमीं शरणां प्रपद्ये और लक्ष्मीर्मे नश्यतां त्वां वृणे आलेख्यवर्णे तपसो अभिजातो वनस्पतिस्ता वृक्षो वटबिल्वहतो मायान्तरायाश्च माया लक्ष्मीः उपैतु मां देवसखः मणिनासः प्रादुर्भूता सकाश्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे षट्पिपासामलं ज्येष्ठा अलक्ष्मीं नाशयाम्यः अभूतिं असमृद्धिं च सर्वां निर्णूत मे गृहात् गन्धर्वाणां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहो पर्वते श्रियं मनसः काममापूते वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमीना प्रजा भूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः सृजन्तो स्निग्धानि चित्रलेखा वसमे गृहे निचन्ते मातरं श्रियं वासय मे कुले देवास्तानि धर्माणि प्रथमान्यराज्यं वैराज्यं परमेश्वरं राज्यं महाराज्यमाधिपत्यमयं समग्रपर्यायीशा सर्वभौमा
धीमहि तन्नो दन्ति प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो हरिः प्रचोदयात् ॐ रुद्रदेहाय विद्महे मेघकन्याय धीमहि तन्नो मेघा प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिं मया दत्तं गृहाणा परमेश्वरे मन्त्रपुष्पाञ्जलिं समर्पयामि। देवाय नित्यं प्रणवाना अवन्दं कुरुतं पशुं यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु दक्षिणा